रूसनाटयोः विवादम् अपाकर्तुं प्रधानमन्त्री आग्रहं कृतवान्। रूसदेशस्य राष्ट्रपतिना पुतिनेन सह प्रधानमन्त्री यूक्रेन सम्बद्धविषयं चर्चितवान्। यूक्रेनदेशे परिलग्न भारतीयानां सुरक्षाम् आलक्ष्य अपि चर्चितम्। अमेरिकीय राष्ट्रपतिना कथितं यत् रूसस्य आक्रमणं विश्वनियमान् विरुद्धं वर्तते। रूसदेशे आर्थिक प्रतिबन्धाः स्थापिताः। G7 देशैः साकम् अन्यः विश्वशक्तिभिः यूक्रेनदेशः समर्थितः। विदेशमन्त्री एस जयशंकरः यूरोपीय संघस्य उपाध्यक्षेण जोसेफ बोरेलेन सह वार्तां कृतवान्। विदेशमन्त्रिणा कथितं यत् संकटम् अपकर्तुं भारतस्य प्रयासाः चर्चिताः। ब्रिटेन समकक्ष साकम् अपि च चर्चा विहिता। यूक्रेनदेशे स्थितानां भारतीय जनानां सुरक्षायै भारतदेशः प्रतिबद्धः। यूक्रेनदेशे भारतस्य राजदूतः पार्थो सत्पथि कथितवान् यत् 24 होरासु स्थितेः समीक्षा करिष्यते। राष्ट्रपतिः रामनाथ कोविन्दः अद्यारभ्य असमयात्रायां गुवाहाट्यां महान अहोम सेनापतेः लचित बोरफुकनस्य 400तम्यां जयन्त्यावसरे एकवर्षं यावत् प्रचाल्यमानस्य समारोहस्य च उद्घाटनं करिष्यति। राष्ट्रिय समर स्मारकस्य अद्य तृतीयवर्षः। दिल्ली राज्यस्य भारतद्वारे स्थित समर स्मारकं देशस्य सैनिकानां कृते श्रद्धाञ्जलिः। अद्यारभ्य नैकानां कार्यक्रमाणाम् आयोजनम्। अभिवादये, अहमस्मि शिक्षा। अत्र भवतां भवतीनां च स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपतिना व्लादिमीर पुतिनेन दूरभाषामाध्यमेन संवादं कृतवान्। राष्ट्रपतिना पुतिनेन प्रधानमन्त्रिणे यूक्रेन सम्बद्धे तत्र स्थितिनां घटनाक्रमे विषये सूचना प्रदत्ता। प्रधानमन्त्रिणा उक्तं यत् रूस नाटो समूहयोः मध्ये मतभेदाः केवलं संवादमाध्यमेन एव अपसारयितुं शक्यते। प्रधानमन्त्री तत्काल संवादाय आग्रहं कृतवान्। तत्रैव प्रधानमन्त्री मोदी यूक्रेने भारतीय नागरिकानां सुरक्षा सम्बन्धे भारतस्य चिन्तायाः विषये अपि राष्ट्रपतिम् असूचयत्। रूस यूक्रेन विवादमालक्ष्य प्रधानमन्त्री श्री मोदी सुरक्षा परिषदा सहोपवेशने स्थितिं समैक्षत। विदेशमन्त्री एस जयशंकरः अमेरिकीय विदेशमन्त्रिणा एंटनी ब्लिंकेन इति सह वार्ता कृतवान्। द्वयोः अपि स्थितेः आकलनं कृतवन्तौ। जयशंकरः कथितवान् यत् वार्ता माध्यमेन एव एतस्य संकटस्य समाधानं करणीयम्। विदेश मन्त्रालयेन यूक्रेन संकटमालक्ष्य वार्ताहरान् सम्बोधयता कथितं यत् यूक्रेन देशे भारतीय छात्राणां सुरक्षा सर्वकारस्य प्राथमिकता वर्तते। Prime Minister has conveyed at the CCS meeting that the topmost priority of the government is the safety and security of Indian nationals, including Indian students, and their evacuation from Ukraine. Prime Minister is scheduled to speak to the President of Russia, Vladimir Putin, shortly. External Affairs Minister will be speaking to the foreign ministers of the countries neighboring Ukraine, namely Poland, Romania, Slovakia, and Hungary. Earlier this evening, he also spoke to the EU High Representative as well as the Foreign Minister of the UK. विदेश सचिवेन प्रोक्तं यत् छात्राणां सुरक्षायै भारतीय दूतावासेन नैकाः पदक्षेपाः उत्थापिताः। We started the registration of Indian nationals in the Ukraine about a month ago. Our embassy anticipated the need to connect and be in contact with all Indian students in the Ukraine. Based on the online registration process that was conducted by our embassy,
we found that there were close to about 20,000 Indian nationals, including students in the Ukraine. Of these, about 4,000 have since left the country. We have taken a number of measures to facilitate flights out of the country. This includes removing the cap on the number of passengers that could fly out of Ukraine that was imposed by the civil aviation authorities of both countries. There was a 440 numbers that could fly out every week. That cap was removed. We also ensured that the number of flights were augmented rapidly from about twice a week to about 2 flights a day. And that enabled us to get at least 4,000 of our citizens and students out. यूक्रेन रूसयोः मध्ये जायमानं संकटं विलोक्य विदेश मन्त्रालयः विशेष दलं निर्मितवान्। यूक्रेनात् भारतीयान् सुरक्षितम् आनेतुम् अस्य दलस्य सदस्याः यूक्रेनस्य सीमावर्तिषु 4 देशेषु हंगरी, पोलैंड, स्लोवाक, रोमानिया इत्यत्र गतवन्तः। यैः भारतीयाः सहायतां स्वीकर्तुं शक्नुवन्ति। भारतेन सुरक्षादृष्ट्या अस्य चयनं कृतम्। अमेरिकीय राष्ट्रपतिना जो बाइडेन इत्यनेन रूस देशोपरि आक्रमणम् अनैतिकं प्रतिपादितं। तेन निगदितं यत् कार्याचरणमिदम् एकपक्षीय वर्तते। रूस देशेन एतस्य सज्जता बहुदिनैः कृतमासीत्। अमेरिकीय राष्ट्रपतिना प्रोक्तं यत् सहयोगी देशैः सह सम्मिल्य रूसोपरि प्रतिबन्धाः समाचरिष्यन्ते। तेन निगदितं यत् नाटो संगठनं युद्धे सह भागितां नैव भजिष्यति। Our forces are not and will not be engaged in the conflict with Russia in Ukraine. Our forces are not going to Europe to fight in Ukraine, but to defend our NATO allies and reassure those allies in the East. As I made crystal clear, the United States will defend every inch of NATO territory with the full force of American power. And the good news is, NATO is more united and more determined than ever. There is no doubt that the United States and every NATO ally will meet our Article 5 commitments, which says that an attack on one is an attack on all. अमेरिकीय राष्ट्रपतिना इदमपि उक्तं यत् अमेरिकायां रूस सम्पत्तीनां निग्रहणं भविष्यति। We're also blocking 4 more major banks. That means every asset they have in America will be frozen. This includes VTB, the second largest bank in Russia, which has $250 billion in assets. As promised, we're also adding the names to the list of Russian elites and their family members that were sanctioned as well. कनाडा देशस्य प्रधानमन्त्री जस्टिन ट्रूडोः रूस देशस्य कठोर क्रियाचरणस्य निन्दा कृतवान्। तेन कथितं यत् रूस देशेन अन्ताराष्ट्रिय सन्धेः नियमानां च उल्लङ्घनं कृतम्। रूस देशः विश्वशान्तिं नष्टवान्, सममेव यूरोपीय देशानां सुरक्षापि अधुना संकटे प्रतीयते। कनाडा देशः स्वः सहयोगी देशैः साकं मिलित्वा रूसं प्रति कठोर पदक्षेपान् कुर्वन् अस्ति। कनाडा देशः यूक्रेन देशेन सह अस्ति। तेन कथितं यत् G7 सदस्य देशैः सह अपि रूसस्य क्रियाचरणम् आलक्ष्य चर्चा जाता। Earlier this morning, I met with G7 partners to coordinate our response. We're also working closely with NATO and our allies. Together, we have made clear that Russian violence, aggression, and violation of international law will not go unpunished. We stand united and steadfast in our support of Ukraine's sovereignty, and we stand in solidarity with the Ukrainian people's right to decide their own future in a free and democratic state. एतस्मिन्नेव अन्तरे संयुक्तराष्ट्रसङ्घाध्यक्षः एंटोनियो गुटेरसः निवेदितवान् यत् युद्धमिदं न भवेत्, सैनिकाः च प्रतिगच्छेयुः। We are seeing Russian military operations inside the sovereign territory of Ukraine on a scale that Europe has not seen in decades. Day after day, I've been clear that such unilateral measures conflict directly with the United Nations Charter. The Charter is clear to the present military offensives. It is wrong, it is against the Charter, it is unacceptable,
but it is not irreversible. I repeat my appeal from last night to President Putin. Stop the military operation. Bring the troops back to Russia. ब्रिटेन देशस्य प्रधानमन्त्री बोरिस जॉन्सनः संसदि उक्तवान् यत् रूसदेशस्य उपरि कठोर आर्थिक प्रतिबन्धाः स्थापिताः सन्ति। ते च प्रतिबन्धाः चिरकालं यावत् स्थास्यन्ति। At the G7 meeting this afternoon, we agreed to work in unity to maximise the economic price that Putin will pay for his aggression. And this must include ending Europe's collective dependence on Russian oil and gas that has served to empower Putin for too long. So I welcomed, again, Chancellor Scholz's excellent decision to halt the certification of Nord Stream 2. Mr. Speaker, countries that together comprise about half the world economy are now engaged in maximising pressure, economic pressure, on one that makes up a mere 2%. For our part today, the UK is announcing the largest and most severe package of economic sanctions that Russia has ever seen. With new financial measures, we're taking new powers to target Russian finance, in addition to the banks we've already sanctioned this week. Today, in concert with the United States, we are imposing a full asset freeze on VTB. तेन कथितं यत् बेलारूसं विरुध्य अपि प्रतिबन्धाः स्थापिताः सन्ति। These trade sanctions will constrain Russia's military, industrial and technological capabilities for years to come. And sanctions will also be applied to Belarus for its role in the assault on Ukraine. Overall, we'll be imposing asset freezes on more than 100 new entities and individuals, on top of the hundreds that we've already announced. This includes all the major manufacturers that support Putin's war machine. केन्द्रीय स्वास्थ्य रसायन उर्वरक मन्त्री डॉ मनसुख मंडावियाः अद्य राजधान्याम् इंडस्ट्री कनेक्ट 2022 इति विषयम् अधिकृत्य आयोजितस्य कार्यक्रमस्य उद्घाटनं करिष्यति। अस्मिन् कार्यक्रमे द्वयोः तान्त्रिक सत्रयोः आयोजनं विधास्यति। अस्य उद्देश्यः वर्तते अनुसन्धानं विकासः च। प्रयोगशालातः उद्योगोपरि ध्यानकेन्द्रीकरणं, पेट्रोल रसायन क्षेत्रे मानवपूञ्जेः कौशलस्य विश्लेषणम्, आत्मनिर्भर भारतस्य सहयोगकरणं चापि एतस्य सम्मेलनस्य मुख्योद्देश्यानि वर्तन्ते। राष्ट्रपतिः रामनाथ कोविन्दः अद्यारभ्य असमयात्रायां वर्तते। अद्य प्रातः राष्ट्रपतिः गुवाहाट्यां स्थितस्य प्रसिद्ध कामाख्या मन्दिरस्य दर्शनमपि करिष्यति। सायंकाले च महान अहोम सेनापतेः लचित बोरफुकनस्य 400तम्याः जयन्त्यावसरे एकवर्षं यावत् प्रचाल्यमानस्य समारोहस्य च उद्घाटनं करिष्यति। राष्ट्रिय समर स्मारकस्य अद्य तृतीयवर्षः। द्वितीय भारतीय द्वारे स्थित समर स्मारकं देशस्य सैनिकानां कृते श्रद्धाञ्जलिरूपेण समर्पितम्। अद्यारभ्य नैकानां कार्यक्रमाणाम् आयोजनं करिष्यति। अस्मिन् अवसरे सेनायाः, नौसेनायाः, वायुसेनायाः च प्रमुखाः, एकीकृत रक्षा समितेः प्रमुखः BR कृष्णा अपि माल्यार्पणं करिष्यति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।